अथ प्रातःकालीन दैनिक देवयज्ञ प्रारंभ। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ पुनन्तु मा देवजनः पुनन्तु मनसा धिया पुनन्तु विश्वाभूतानि जातवेदपनिहिमम्। ॐ अपवित्रपवित्रेण पुनिहिमा सुखिणा देवदिद्यत अग्नय कृता कृतं क्रतुं रण। ॐ आपोहिष्ठामयो भवस्तानूर्जितधातन महेरणाय चक्षसे। ॐ जुवः शिवतमो रसतस्य भायय तेहन उषतिर्वमातर। ॐ तस्मात् अरं गमाम भोजस्य क्षयाय जिन्मथ आपजन यथाचनम्। ॐ ईर्षणं वर्जनं क्यन्ति चर्षणीनाम् आपयाच्छामि भेषयम्। अग्नि च विश्वं भुवम्। ॐ सन्नो देवीरभीष्टय आपो भवन्तु वीतये संयुरविश्रवसन्तु नः। ॐ तस्य श्रीब्रह्मणो द्वितीयप्रहरार्धे वैवस्वते मन्वन्तरे अष्टाविंशतितमे कलियुगे कलिप्रथमचरण एकवृन्दः षण्णवतिकोटिः 8,53,000 त्रयोविंशाधिके शततमे सृष्टिसंवत्सरे नवनवति उत्तरद्विसहस्रतमे विक्रमाब्धे एकशतवरि अष्टनवतितमे श्रीमद्यानन्दाब्धे सूर्यदक्षिणायणे शरतऋतौ अस्मिन् मासे कृष्णपक्षे चतुर्दश्यां तिथौ उत्तरा फाल्गुनी नामधेय नक्षत्रे कन्यालग्ने शनिवासरे प्रातःकाले सुलग्न समन्विते माङ्गलिकमुहूर्ते जम्बूद्वीपे आर्यावर्तान्तर्गते भरतखण्डे उत्कलप्रान्ते तत्रस्थ सुवर्णपुरमण्डले विनिका जनपदे असुरगढग्रामे लोकेश्वर गृहाश्रमे अस्थायी पवित्रयज्ञशालायां विश्वकल्याणार्थे ग्रामकल्याणार्थे गृहकल्याणार्थे स्वपरिवारकल्याणार्थे दैनिक अग्नि होत्रदेवयज्ञ क्रियते। अनेन कर्मणा आध्यात्मिक ताप आदिभौतिक ताप आदिदैविक ताप त्रिताप शान्त्यर्थं श्रेयः प्रेयो भुक्तिमुक्ति सिद्ध्यर्थं सकलारिष्टविनाशार्थं परमेश्वर प्राप्त्यर्थं धर्मभावना प्रबोधार्थम् आर्यत्व सम्पादनार्थं च भवन्तम् आचार्यत्वेन परैतत्वेन वा वृण। ॐ वृतस्मि। ॐ स्वस्ति न इन्द्रो वृद्धसभा स्वस्ति न पूषा विश्ववेदः स्वस्ति नस्तार्क्ष्योऽरिष्टनेमि स्वस्ति न बृहस्पति ददातु। ॐ भद्रं कर्णभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्रा स्थिरैरङ्गैस्तुष्टुवांसतनुर्विवसे मयि देवं हितं यदायु। ॐ अमृतोपसृणमसि स्वाहा। ॐ अमृताभिधानमसि स्वाहा। ॐ सत्यं जस श्रीमयि श्री सत्यं स्वाहा। ॐ वामास्तु। ॐ नसो मे प्राणस्तु। ॐ अक्षिण मे चक्षुरस्तु। ॐ कर्णय मे श्रोत्रमस्तु। ॐ बाहुर्मे बलमस्तु। ॐ उर्वोम ओजस्तु। अमरिष्टानि व्यङ्गानि तनुतन्मा मे सन्तो। अथेश्वरस्तुति प्रार्थना उपासना प्रकरणम्। ॐ विश्वानि देवसवितदुरितानि परासुव यद्भद्रं तन्वासुव ये सविता प्राणेश्वर ज्ञानमिनति दुष्टदुर्व्यसन कर्म नाशये झटति भद्रव्यवहार दिय आम हृदय भरी प्रार्थना की देव भवु कर पारी। ॐ हिरण्यगर्भ समवर्तताग्रीभूतस्य जातः पतिरेक आसीत्। सदाधार पृथिवी यामतेमं कस्मै देवाय हविषा विधेम। लोकप्रकाशक तेजपुञ्ज स्वामी ତୁମେ ଜଗତ କର୍ତ୍ତା। ସୃଷ୍ଟି ପୂର୍ବ ତୁମେ ରହିଛ ଏକାକୀ, ସକଳ ବିଶ୍ୱ ବିଧାତା। ସଚରାଚରର ପାଳକ ପୋଷକ ବିଶ୍ୱବନ୍ଦ୍ୟ ଭଗବାନ, ଦିଅ ସୁଖ ଶାନ୍ତି ହେ ଆନନ୍ଦ ଦାତା, ଘେନ ଆମ୍ଭ ନିବେଦନ। ଓମ୍ ଆତ୍ମଦା ବଳଦା यस्य विश्व उपासते, प्रशेषं यस्य देवः, यस्य छायामृतं यस्य मृत्युः, कस्मै देवाय हविषा विधेम। जगत करता आत्मज्ञानदाता ସର୍ବବନ୍ଦ୍ୟ ଭଗବାନ, ତବାଶ୍ରୟ ମୋକ୍ଷ ଅନାଶ୍ରୟ ମୃତ୍ୟୁ ନିରାଟ ସତ୍ୟ ବଚନ। ତବାଶ୍ରିତ ହୋଇ ବିଶ୍ୱ ବିଜ୍ଞଜନ ମାନନ୍ତି ନ୍ୟାୟ ଶାସନ। ଆନନ୍ଦ ସ୍ୱରୂପ ସୁଖ ଶାନ୍ତି ଦାତା ତବ ଆଜ୍ଞା କରୁ ପାଳନ। ଓମ୍ ଯଃ ପ୍ରାଣतो ନିମିଷतो महिତ୍वैक इद्राजा जगतो बभूव, य ईशे ऐस्य द्विपद चतुष्पदः, कस्मै देवाय हविषा विधेम। हे सचिदानन्द ईश्वर ଜଗତ ସଞ୍ଚାଳକ, ସ୍ଥାବର ଜଙ୍ଗମ ପ୍ରାଣୀଙ୍କ ଏକମାତ୍ର ପାଳକ, ପଶୁ ପକ୍ଷୀ କୀଟ ପତଙ୍ଗ ସର୍ଜିଅଛ ମାନବ, ଶ୍ରଦ୍ଧା ଭକ୍ତି ଅର୍ଘ୍ୟ ଅରପି ଅର୍ଚ୍ଚନା କରୁ ତବ। ॐ येन दौरुग्रा पृथिवी च दृढा, येन स्वस्तवितं येन नाकः, यो अन्तरिक्षे रजसो विमानः, कस्मै देवाय हविषा विधेम। जगत करता ସୁଖ ଶାନ୍ତି ଦାତା ବିଶ୍ୱବନ୍ଦ୍ୟ ଭଗବାନ, ଭୂଲୋକ ଦ୍ୟୁଲୋକ ପାଳକ ଧାରକ ଘେନ ନମ୍ର ନିବେଦନ। ସ୍ୱୟଂ ଲୋକ ଲୋକାନ୍ତର ସଞ୍ଚାଳକ ଅନ୍ତରିକ୍ଷେ ବିରାଜିତ, କରୁଣା ନିଧାନ ଆନନ୍ଦ ସ୍ୱରୂପ ତୁମେ ହିଁ ଜଗତ ତାତ। ॐ प्रजापतेन त्वदेतानन्यो विश्वा जातानि परिता बभूव, यत्कामास्ते व्यूमस्तान्मस्तु वयं श्याम पतयोरेण। प्रियपालक परमेश्वर ସର୍ବଜୀବଜନକ, ସର୍ବଶ୍ରେଷ୍ଠ ସର୍ବବ୍ୟାପକ ସର୍ବଜୀବ ରକ୍ଷକ, ମନୋବାଞ୍ଛା କର ପୂରଣ ଏହା ହିଁ ନିବେଦନ। ଯେଉଁ ଶୁଭ କର୍ମ ଆଚରି କରନ୍ତି ଦେବଗଣ, ରାଜ ଐଶ୍ୱର୍ଯ୍ୟର ସ୍ୱାମୀ କର ହେ ବିଶ୍ୱ ପିତା, ପ୍ରାର୍ଥନା ଆମର ଏତିକି ହେ ଜଗତ କର୍ତ୍ତା। ଓମ୍ ସାନବନ୍ଧୁର୍ଜନିତା ସବିଧାତା ଧାମାନି ବେଦ ଭୁବନାନି ବିଶ୍ୱ, यत्र देव अमृतमानुषाना स्तुति ଧାମନମଧୈରନ୍ତ। ହେ ମାନବ ଗଣ ଶୁଣ ବେଦର ବାରତା, ଈଶ୍ୱର ଆମ୍ଭ ଭାଇ ବନ୍ଧୁ ପିତା ମାତା, ରକ୍ଷକ ପାଳକ ମୋକ୍ଷାନନ୍ଦ ସେ ଅଟନ୍ତି, ମୋକ୍ଷାନନ୍ଦୀ ଦେବଗଣ ହରଷେ ରହନ୍ତି। ॐ अग्नयनाय सुपथाराय अस्मान् विश्वानि देव भुवनानि विद्वान्, जोयोद्यस्मजुहुराणमेनो भैष्टान्ति नमुक्ति विधेम। ପଥ ପ୍ରଦର୍ଶକ ଜଗତ ନାୟକ ସୁପଥେ ସଦା ଚଳାଓ, କୁଟିଳତା ପାପ ଅନ୍ୟାୟ ପଥରୁ ଆମକୁ ଦୂରେଇ ଦିଅ। ଧନ ଧାନ୍ୟ ପାଇଁ ଆପ୍ତ ପୁରୁଷଙ୍କ ନ୍ୟାୟ ମାର୍ଗ ଅନୁସରି, ତବାସ ହୋଇ ଏ ଭବ ସାଗରୁ ଅବଶ୍ୟ ହୋଇବୁ ପାରି। ଇତି ଈଶ୍ୱର ସ୍ତୁତି ପ୍ରାର୍ଥନା ଉପାସନା ପ୍ରକରଣम्। अथ दीपप्रज्वलनमन्त्रः। ॐ अग्निमीडे पुरोहितं यज्ञस्य देवमृत्यं होतारं रत्नधातमम्। अथ अग्न्याधानमन्त्रः। ॐ भूर्भुवः स्वः। ॐ भूर्भुवः स्वधुरिव भुवना पृथिवीव वरिम्णा तस्यादि पृथिवी दीवययनी पृष्टि अग्निमन्नादमन्ना ध्यायादधि। ॐ उद्बुद्धिस्याग्नय प्रतिजागृहीतमिष्टापूर्ति संसृजेथामयं च अस्मिन् सदते अद्यतस्मिन् विश्वे देव जयमानस्य सीदत। समिदाधानमन्त्रः। ॐ अयन्त इदनात्मा जातवेदस्तेन ध्यस्ववर्धस्व चेदवर्धय यास्मां प्रजया पशुभिब्रह्मवर्चसेनन्नादेन समेधय। ॐ स्वाहा। इदं अग्नये जातवेदसे इदं नमः। ॐ समिधाग्ने दुवस्यद्घृतेर्बोधयतातिथिम् अस्मिन् हव्याजुहोतन स्वाहा। इदं अग्नये इदं नमः। ॐ सुसमिधाय शोचिषे घृतं तीव्रं जुहोतन अग्नये जातवेदसे स्वाहा। इदं अग्नये जातवेदसे इदं नमः। ॐ तं त्वा समिद्भिरङ्गिरो घृतेन वर्धयामसि व्राचो चाजविष्ट। ॐ स्वाहा। इदं अग्नये अङ्गिरसे इदं नमः। पञ्चघृताहुतिमन्त्रः। ॐ अयन्त इदनात्मा जातवेदस्तेन ध्यस्ववर्धस्व चेदवर्धय यास्मां प्रजया पशुभिब्रह्मवर्चसेनन्नादेन समेध। ॐ स्वाहा। इदं अग्नये जातवेदसे इदं नमः। ॐ अयन्त इदनात्मा जातवेदस्तेन ध्यस्ववर्धस्व चेदवर्धय यास्मां प्रजया पशुभिब्रह्मवर्चसेनन्नादेन समेध। ॐ स्वाहा। इदं अग्नये जातवेदसे इदं नमः। ॐ अयन्त इदनात्मा जातवेदस्तेन ध्यस्ववर्धस्व चेदवर्धय यास्मां प्रजया पशुभिब्रह्मवर्चसेनन्नादेन समेध। ॐ स्वाहा। इदं अग्नये जातवेदसे इदं नमः। ॐ अयन्त इदनात्मा जातवेदस्तेन ध्यस्ववर्धस्व चेदवर्धय यास्मां प्रजया पशुभिब्रह्मवर्चसेनन्नादेन समेध। ॐ स्वाहा। इदं अग्नये जातवेदसे इदं नमः। ॐ अयन्त इदनात्मा जातवेदस्तेन ध्यस्ववर्धस्व चेदवर्धय यास्मां प्रजया पशुभिब्रह्मवर्चसेनन्नादेन समेध। ॐ स्वाहा। इदं अग्नये जातवेदसे इदं नमः। जलप्रसेचनमन्त्रः। ॐ अदिति अन्यमन्यस्व। ॐ अनुमते अन्यमन्यस्व। ॐ सरस्वते नमन्यस्व। ॐ दिवसविता प्रासुव यज्ञपतिं भगाय दिव्यो गन्धर्व केतपो केत्वन्न पुनातु वाचस्पतिर्वाचन स्वदतु। ॐ अग्नये स्वाहा। इदं अग्नये इदं नमः। ॐ सोमाय स्वाहा। इदं सोमाय इदं नमः। ॐ प्रियापते स्वाहा। इदं प्रियापते इदं नमः। ॐ इन्द्राय स्वाहा। इदं इन्द्राय इदं नमः। ॐ सूर्यो ज्योति ज्योतिसूर्य। स्वाहा। ॐ सूर्यवर्चो ज्योतिवर्चा स्वाहा। ॐ ज्योति सूर्य सूर्य ज्योति स्वाहा। ॐ सजुर्देवेन सवित्रा सजोरोषचन्द्रवत्या जुषाण सूर्यवेतो स्वाहा। ॐ अग्नि ज्योति ज्योतिरग्नि स्वाहा। ॐ अग्निवर्चो ज्योतिवर्चः स्वाहा। ॐ स्वाहा। ॐ सजुर्देवेन सवित्रा सजुरात्रेन्द्रवत्या जुषाणो अग्निवेतो स्वाहा। ॐ भूरग्नये प्राणाय स्वाहा। इदन्मग्नये प्राणाय इदन्नमम। ॐ भुवर्वायवे अपानाय स्वाहा। इदं वायवे अपानाय इदन्नमम। ॐ स्वरादित्याय व्यानाय स्वाहा। इदं मादित्याय व्यानाय इदन्नमम। ॐ भूर्भुव स्वर्ग्निवादित्येभ्य प्राणपानव्यानेभ्य स्वाहा। इदन्मग्निवादित्येभ्य प्राणपानव्यानेभ्य इदन्नमम। ॐ आपो ज्योति रसोऽमृतं ब्रह्म भूर्भुवस्वरों स्वाहा। ॐ यामेधां दीवगणः पितरश्च पासति त्वया मामद्य मेध अग्नमेधाविनं कुरु स्वाहा। ॐ विश्वानि दिवसवितदुरितानि पराशुभ यद्भद्रं तन्वाशुभं स्वाहा। ॐ अग्ननय सुपथारायस्मन् विश्वानि दीपवयुनानि विद्वान् जुयोद्यस्मजुराणुमेनु वैष्टान्ते नमक्ति विधिम स्वाहा। ॐ आ ब्रह्मन् ब्राह्मणं ब्रह्मवर्चसे जाताम् आराष्ट्रे राजन्य शिरसे व्यतिव्याधि महारथो जातां दुग्धीर्धेन वडा नडवानासु शक्तिपुरं धीजुषा जिष्णुरथेष्ट सवयोजुवस्य जयमानस्य वीरजातां निकामे निकामनः पर्जन्यवर्षतो फलवत्यनो सद पच्यन्तं योगक्षमनकल्पतां स्वाहा। इदं राष्ट्राय इदं नमः। ॐ ओदन्यदित्यः कृमिहन्तु निम्रोचनहन्तु रश्मिभिहन्तः कृमय गव्यं स्वाहा। इदनादित्य गणभ्य इदं नमः। ॐ शिशक्तं शिष्यामयं कर्णशूलं विलहितं सर्वः शिष्यण्यति रोगं बहिर्निमन्त्रयं स्वाहा। इदं सूर्याय इदं नमः। ॐ अग्नय वैश्वानरः वैश्वर्मा देवी पाहि। ॐ स्वाहा स्वा इदं वैश्वानराय इदं नमः। ॐ नमस्तु ते निरुते तीघ्न तेजः अयस्पयान विचिता बन्धपाशं यमो मह्यं पुनरितत्त्वा ददामि तस्मै यमाय नमस्तु ते मृत्याय। ॐ स्वाहा। इदं यमाय इदं नमः। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ विश्वानि देव सवितदुरितानि पराशुव यद्वदं तन्वाशुवं स्वाहा। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ विश्वानि देव सवितदुरितानि पराशुव यद्वदं तन्वाशुवं स्वाहा। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ विश्वानि देव सवितदुरितानि पराशुव यद्भद्रं तन्वाशुवं स्वाहा। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ विश्वानि देव सवितदुरितानि पराशुव यद्भद्रं तन्वाशुवं स्वाहा। ॐ स्तुता मया वरदा वेदमाता प्रचोदं तं पापमानिन्द्रियाणाम् आयु प्राणं प्रियं पशुं कीर्तिं द्रविणं ब्रह्मवचसं मया दत्ता व्रतं ब्रह्मलोकं स्वाहा। इदं गायत्री नमः। ॐ स्तुता मया वरदा वेदमाता प्रचोदं तं पापमानिन्द्रियाणाम्। आयुप्राणं प्रियं पशुं कीर्तिं द्रविणं ब्रह्मवर्चसं मय्य दत्त्वा विरतं ब्रह्मलोकं स्वाहा। इदं सावित्री मम। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ विश्वानि देव सवितदुरितानि पराशुभ यद्वदं तन्वाशुभं स्वाहा। ॐ सर्वं वै पूर्णं स्वाहा। ॐ सर्वं वै पूर्णं स्वाहा। ॐ सर्वं वै पूर्णं स्वाहा। ॐ ते सीतेमयि देहि। ॐ बीजमसि बीजमयि देहि। ॐ बलमसि बलमयि देहि। ओजसि ओजमयि देहि। ॐ मन्यरसि मन्यमयि देहि। ॐ सवसि सोमयि देहि। ॐ तनुपाक्सि तन्मय पाहि। ॐ आयुर्दा अग्निस्य आयुर्मे देहि। ॐ वर्चदा अग्निस्य वर्चमे देहि। ॐ अग्ने जन्मे तन्मं तन्म आपृणम्। ॐ धामे देव सविदादो धातु। ॐ धामे देवी सरस्वती आदो धातु। ॐ धामे अस्मिन् देववाद्यतां पुष्करसयो। ॐ वाक्चमापयताम्। ॐ प्राणशमापयताम्। ॐ चक्षुषमापयताम्। ॐ श्रोत्रं समापयताम्। ॐ जसुबलसमापयताम्। ॐ मे धामयि प्रियां मयग्नितेजो धातु। ॐ मे धामयि प्रियां महेन्द्र इन्द्र धातु। ॐ मे धामयि प्रयां मयि सूर्यभ्राजो दधातु। पूजनीय प्रभु हमारे भाव उज्ज्वल कीजिए। छोड़ देवे छल कपट को मानसिक बल दीजिए। मानसिक बल दीजिए। पूजनीय प्रभु हमारे भाव उज्ज्वल कीजिए। छोड़ देवे छल कपट को मानसिक बल दीजिए। प्रभु मानसिक बल दीजिए। वेद की बोले ऋचाए सत्य को धारण करे। हर्ष में हो मग्न सारे शोक सागर से तरे। अश्वमेधा दिकर चाये यज्ञ पर उपकार को। धर्म मर्यादा चला कर लाभ दे संसार को। नित्य श्रद्धा भक्ति से यज्ञादि हम करते रहें। रोग पीड़ित विश्व के संताप सब हरते रहें। भावना मिट जाए मन से पाप अत्याचार के। कामनाएं पूर्ण होए यज्ञ से नर नारी की। लाभकारी हो हवन हर प्राणधारी के लिए। वायु जल सर्वत्र हो शुभ गंध को धारण किए। स्वार्थ भाव मिटे हमारा प्रेम पथ विस्तार हो। ईदन मम का स्वार्थ का प्रतीक में व्यवहार हो। प्रेम रस में मग्न होकर वंदना हम कर रहे। नाथ करुणा रूप करुणा आपकी सब पर रहे। यज्ञ रूप प्रभु हमारे भाव उज्ज्वल कीजिए। छोड़ देवे छला कपट को मानसिक बल दीजिए प्रभु, आत्मिक बल दीजिए। ॐ देव शान्तिरन्तरिक्षं शान्ति पृथिवी शान्ति रापः शान्तिरोषधः शान्ति वनस्पतः शान्ति विश्वदेवा शान्ति ब्रह्म शान्ति ग्राम शान्ति गृह शान्ति स्वपरिवार शान्ति सर्वं शान्ति शान्तिरेव शान्ति सामा शान्तिरेधि। ॐ शान्तिः शान्तिः शान्तिः। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। सबका भला करो भगवान, सब पर दया करो भगवान, सब पर कृपा करो भगवान, सबका सर्वविध कल्याण। हे ईश सब सुखी हो, कोई न हो दुखारी, सब हो निरोग भगवान धन धान्य के भंडारी। सब भद्र भाव देखें सन्मार्ग के पथिक हो, दुखिया न कोई होवे सृष्टि में प्राणधारी, दुखिया न कोई होवे सृष्टि में प्राणधारी। ओम जो बोले स्वाभय वैदिक धर्म की जय, मर्यादा पुरुषोत्तम श्री रामचंद्र की जय, योगेश्वर भगवान कृष्ण महाराज की जय, व्याकरण सूर्य गुरुवर प्रियानंद की जय, गुरु स्वामी दयानंद की जय, अमर श्री स्वामी श्रद्धानंद की जय, धर्मवीर पंडित लेखराम की जय, वेदाचार्य ध्रुवानंद गुरु महाराज की जय, देश धर्म पर बलिदान वाले वीरों की जय, आर्यवर्त के ऋषि मुनियों की जय, धरती माता की जय, भारत माता की जय, पावानी गौ माता की जय। आर्य समाज अमर रहे, वेद की ज्योति चलती रहे, ओम का झंडा ऊंचा रहे, हमारा जीवन सफल हो। कृण्वन्तु विश्वमर्यां सत्य सनातन पवित्र वैदिक मानव धर्म की जय। वंदे मातरम, वंदे मातरम, वंदे मातरम। वैदिक प्रणवध्वनि ओम। हे भगवान परम पिता परम जगत परम प्रभु, संसार सुखी कर प्रभु, विश्व मंगल कर प्रभु, प्राणी रे सद्भार प्रभु, जीवा जगत उद्धार प्रभु, समस्त सुख प्राप्ति कर प्रभु। ओम।